ಕಲ್ಯಾಣ ವಿಶ್ವದ ಕಲ್ಯಾಣ, ವೆಂಕಟೇಶ ಕಲ್ಯಾಣ ವಿಶ್ವದ ಕಲ್ಯಾಣ. हस्त वेदार्थ विधे विखनसे नमः। श्री गोविंद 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 श्री महाविष्णोः आग्नेय प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे शकाब्दे मेरोः दक्षिणे पार्श्वे श्री आदिवराह क्षेत्रे वेंकटाचले श्री श्रीनिवासस्वामिनः दिव्यसन्निधौ अस्मिन् वर्तमानेन व्यावहारिक चान्द्रमानेन प्रभवादि षष्टि संवत्सराणां मध्ये शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ श्री श्रीनिवासस्वामिनः प्रीत्यर्थं మమ గోత్రోద్భవస్య మీ గోత్రములు స్మరించుకోండి. మమ నామధేయస్య మీ పేర్లను స్మరించుకోండి. ధర్మపత్ని సమేతస్య మీ భార్య పేరును స్మరించుకోండి. సహకుటుంబస్య మీ పిల్లల పేర్లు మీ కుటుంబ సభ్యుల పేర్లు స్మరించుకోండి. క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్యానాం అభివృద్ధ్యర్థం ధర్మార్థ కామమోక్ష చతుర్విధ పురుషార్థ సిద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వకార్య ఆనుకూల్యత సిద్ధ్యర్థం శ్రీ శ్రీనివాసస్వామినః కళ్యాణోత్సవ కర్మాంగం లోకక్షేమార్థం ఆచార్యముఖేన శ్రీ వైఖానస భగవచ్శాస్త్ర ఉక్తమార్గేణ అహం కారయిష్యే. సర్వం శ్రీ భూనీల సమేత శ్రీ శ్రీనివాసార్పణమస్తు. కళ్యాణాద్భుతగాత్రాయ కామితార్థప్రదాయినే శ్రీమద్వేంకటనాథాయ శ్రీనివాసాయ ತೇ ನಮಃ. ನಿಖಿಲ ಲೋಕಕ್ಕೆ ಪ್ರಾಣಭೂತನಾಗಿರುವ ಪರಮಾತ್ಮನ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದ ಶುಭ ವೇಳೆಯಲ್ಲಿ ಮಧುಮಗನಾಗಿ ವಿರಾಜಮಾನನಾಗಿರುವ ಶ್ರೀ ಶ್ರೀನಿವಾಸನನ್ನು ವಧುಗಳಾಗಿ ಶೋಭಿಸುತ್ತಿರುವ ಶ್ರೀದೇವಿ ಭೂದೇವಿಯರನ್ನು ನಮಸ್ಕರಿಸುತ್ತಾ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದ ಪ್ರತ್ಯಕ್ಷ ಪ್ರಸಾರವನ್ನು ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ಭಕ್ತಿ ಚಾನಲ್ ಭಕ್ತರಿಗಾಗಿ ಪ್ರಸಾರ ಮಾಡುತ್ತಿದೆ. ಕಲ್ಯಾಣೋತ್ಸವದ ಶುಭ ವೇಳೆಯಲ್ಲಿ ಪರಮಾತ್ಮನು ಸರ್ವಾಭರಣಭೂಷಿತನಾಗಿ ಮಂದಹಾಸವನ್ನು ಬೇರುತ್ತಾ ಕಸ್ತೂರಿ ತಿಲಕವನ್ನು ತನ್ನ ಲಲಾಟ ಫಲಕದಲ್ಲಿ ಇರಿಸಿಕೊಂಡಿದ್ದಾನೆ. ಕಲ್ಯಾಣೋತ್ಸವ ಪ್ರಾರಂಭವಾಗಿದೆ. ಶ್ರೀಲಕ್ಷ್ಮೀ ವಲ್ಲಭಾರಂಭಾಂ ವಿಖಣೋ ಮುನಿಮಧ್ಯಮಾಂ ಅಸ್ಮದಾಚಾರ್ಯ ಪರ್ಯಂತಾಂ ವಂದೇ ಗುರು ಪರಂಪರಾಂ. ಭಗವತೋ ಫಲೇನ ಭಗವತೋ ವೀರ್ಯೇಣ ಭಗವತಸ್ತೇಜಸ ಭಗವತಃ ಕರ್ಮಣ ಭಗವತಾನುಗೃಹೀತೋ ಭಗವತಾನುಧ್ಯಾತೋ ಭಗವನ್ ಧ್ಯಾತ್ವಾ ಭಗವತ್ಕರ್ಮ ಕರಿಷ್ಯಾಮಿ. तद्भगवाननुमन्यताम्। प्राणानायम्याम् ॐ भोः। अस्य देवदेवस्य भगवतो नारायणस्य श्रीपतेः पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्री भो समेत श्री श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्मणि सर्वोपकरणशुद्ध्यर्थं वृद्ध्यर्थं शान्त्यर्थम् अभ्युदयार्थं च शुद्धिपुण्याहवाचनं करिष्ये। आदौ निर्विघ्नेन परिसमाप्त्यर्थं विश्वक्सेनाराधनं करिष्ये। तरङ्गत्वेन करकाराधनं करिष्ये। ॐ धारासु सप्तशतमानसेषु सरस्सरित्सु परिपूरतेषु आपो विगृह्णन् प्रतपादयिष्ये गृणोमि धत्तागुं सिजगुं शर्माम् इदमापः शिवा शिवतमाः शान्ता शान्ततमाः शुभा शुभतमाः पोता पोततमाः पुण्या पुण्यतमा मेध्या मेध्यतमा अमृता अमृतरसाः पोता ब्रह्म पवित्रेण पोता सूर्यस्य रश्मिभिः। एते शतं व्रणीये सहस्रं यज्ञयाः पाशाविततात् पुरुत्रां तेभ्यो न इन्द्रस्य विदोत विष्णुर्विश्वे देवां मुञ्जन्तु मरुतस्वस्याम्। ॐ वरुणमावाहयामि प्रदेशमावाहयामि रक्ताम्बरधरमावाहयामि यादस्पतिमावाहयामि वरुणस्य इदमासनं वरुणाय नमः। पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि पुण्यपुष्पैः पूजयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि वरुणाय नमः। सर्वोपचारान् समर्पयामि। ॐ विश्वक्सेनं सकलविबुधप्रौढसैन्याधिनादं मुद्राचक्रे करतलयुगे शङ्खदण्डो दधानं मेघश्यामं सुबनिमकुटं पीतवस्त्रं शुभाङ्गं ध्यायेद्देवं विजृतनुजं सूत्रवत्या समेतम्। ॐ आग्नेयो यस्माद्यजामहे त्वा विश्वेशधात्वं महितोण शम्भो वैराजन्ते सुहृदन्निदत्तां प्रैषामदेशो विपदानामनाभिर्यामे सस्तां धनितां ददातो। पद्माकारमण्डले ॐ भोः विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि नित्यानपायिनमावाहयामि तद्दक्षिणे सूत्रवतीमावाहयामि सूत्रवती जया सहित श्री विश्वक्सेनाय नमः। पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि पुण्यपुष्पैः पूजयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि। भवद्भिरणज्ञातः सुपुण्यं पुण्याहं वाचयिष्ये वाच्यतां सुपुण्याहं करोमि कुरुष्व स्वस्ति सुप्रोक्षितम् अस्तु। प्रजापतिः प्रियतां प्रियतां प्रजापतिः शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु ईतयः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु ईतयः शुभानि वर्धन्तां वर्धतां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु ईतयः शुभानि वर्धन्तां वर्धन्तां शुभानि। ॐ अतो देवा अवन्तनो यतो विष्णुर्वचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्वचक्रमे त्रेधा नददे पदं समूढमस्य पागुंसरे त्रीणि पदाविचक्रमे विष्णुर्गोपा अधा आप्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यतेतो व्रतानि पश्पशे इन्द्रस्य युज्यशखा तद्विष्णोः परमं पदकं सदा पश्यन्ति शूरयः दिवीव चक्षुदारदं तद्विप्रासो विपन्यवो जाग्रवागुं सस्समिन्दते विष्णोर्यत्परमं पदं द्रविणोधा द्रविणशस्त्रस्य द्रविणोधा सनरस्य प्रियं सद द्रविणोधा वीरवती मिषन्नो द्रविणोधारा आसते दीर्घमायुः विद्युन्नया पतन्ति तविद्योर्भरन्ति मे अप्याकाम्या आनि जनिष्ठो अपोनर्यस्सुजा अतः प्रोर्वसी स्तरत दीर्घमायुः नवो नवो भवति जायमानोऽह्ना आं केतुरसुषा मेत्यग्रे भागं देवेभ्यो विददात्यायन् प्रचन्द्रमा आस्तिरत दीर्घमायुः विद्युन्नया पतन्ति तविद्योर्भरन्ति मे अप्याकाम्या आनि जनिष्ठो अपोनर्यसुजा अतः प्रोर्वसी स्तरत दीर्घमायुः शतञ्जी इव शरदो वर्धमानः शतं हे एमन्तां शतमुपशन्तां शतमिन्द्राग्ने सविता बृहस्पतिशतायुषा हविषेमं पुनर्दुः यत्पुण्यं नक्षत्रं तद्भड्गुरवेतोपव्युषं यदा वै सूर्य उदयति अध नक्षत्रं नयति यावत् तत्र सूर्यो गच्छेत् यत्र जगन्यं पश्येत् तावत् कुर्वेत् पुण्याः एव कुरुते। ॐ भोः। श्री श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्मणि पुण्याहं भवन्तो अभ्रवन्तो पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो अभ्रवन्तो पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो अभ्रवन्तो पुण्याहं कर्मणोऽस्तु। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पोषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योऽरिष्टनेमि स्वस्ति नो बृहस्पतिर्ददातु। श्री श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्मणि पुण्याहं स्वस्तिं भवन्तो अभ्रवन्तो कर्मणे स्वस्ति। पुण्याहं स्वस्तिं भवन्तो भ्रवन्तो कर्मणे स्वस्ति पुण्याहं स्वस्तिं भवन्तो भ्रवन्तो कर्मणे स्वस्ति हृद्यास्म हव्ये नम सोमसद्या मित्रं देवं मित्रधेयन्नो अस्तु अनुराधान् हविषा वर्धयन्तः शतञ्जीवेम शरदः सवीराः। श्री श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्मणि पुण्याहं वृद्धिं भवन्तो भ्रवन्तो कर्मर्जतां पुण्याहं वृद्धिं भवन्तो भ्रवन्तो कर्मर्जतां पुण्याहं वृद्धिं भवन्तो भ्रवन्तो कर्मर्जतां वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपोहिष्ठामयो भुवस्तानवूर्जे तधातना महेरणाय चक्षुषे योवश्यवदमोरसस्तस्य भाजयते हनः वशधैरेव मातरः तस्मा अरङ्गमामवो यस्य क्षया जन्वधाम् आपो जनेता जनः दिविश्रयस्वान्तरिक्षेधस्व पृथिव्याः सम्भवद्ब्रह्मवर्चसवसि ब्रह्मवर्चसायित्वा पवमानस्सुवर्जनः पवित्रेण विचर्षणिः यः पोता स पुनातु मां पुनन्तु मादेव जनाः पुनन्तु मनवोधयां पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहिमा शुक्रेण देवदीद्यत् अग्ने कृत्वा कृतो गुम्रणु यत्ते पवित्रमर्चुषी अग्ने वरदमन्तरा ब्रह्मतेन पुनीमहे उपाभ्यां देवसवितः पवित्रेण सवेण च इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषभिः संवृतगुं रसं तस्मै सरस्वती दुहे क्षीरगुं सर्पिर्मधोदकं पावमान्यः पुनन्तु मां प्राजापत्यं पवित्रं शतोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रस्सु नीतिः सहमापुनातो सोमस्वस्त्यावरुणः समीच्या यमो राजा प्रमृणाभिः पुनातमा जातवेदा मोर्जयन्त्या पुनातो तच्चंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः। प्राच्यां दिशि देवाऋत्विजो मार्जयन्तां दक्षिणायां दिशि मासाः पितरो मार्जयन्तां दीत्यां दिश्यापवोषधयो वनस्पतयो मार्जयन्ताम् ऊर्ध्वायां दिशि यज्ञः संवत्सरो यज्ञपतिर्मार्जयन्ताम् अधो धराधरैर्नागेभ्यो मार्जयन्ताम् अनोरणीयान् महतो महीयान् आत्मा गुहायां निहितोश्च जन्तोः तमक्रतुं पश्यति वीतशोको धातुः प्रसादान् महिमानमीशं सप्त प्राणाः प्रभवन्ति तस्मात् सप्तार्षिषः समितः सप्त जिह्वाः सप्त इमे लोका येषु चरन्ति प्राणा कुहाशयां निहिताः सप्त सप्ताः अतः समुद्रा गिरेश्च सर्वेऽस्मात् स्यन्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वावोषधयोरसाश्च येनैष भूतस्तिष्ठत्यन्तरात्मा ब्रह्मा देवानां पदवीः कवीनां ऋषिर्विप्राणां महिषो मृगाणां श्येनो गृध्रानागुस्वरतिर्वणानागुं सोमः पवित्रमध्येतिरेवन् वरुणाय नमः विश्वक्सेनाय नमः पुनः पाद्यार्घ्याचमनीं समर्पयामि वरुणाय नमः विश्वक्सेनाय नमः सर्वोपचारान् समर्पयामि क्षेमार्थं पुनरागमनाय च। ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದ ಪ್ರಾರಂಭಿಕವಾದಂತಹ ಪ್ರಕ್ರಿಯೆಯನ್ನು ಅರ್ಚಕರು ನಿರ್ವಹಿಸಿದ್ದಾರೆ. ವಿಶ್ವಕ್ಸೇನಾರಾಧನಾದಿ ವಿಧಿಗಳನ್ನು ಕೈಗೊಳ್ಳುವುದರ ಮೂಲಕ ಕಲ್ಯಾಣೋತ್ಸವದ ಶುಭಾರಂಭವನ್ನು ನೆರವೇರಿಸಿದ್ದಾರೆ. ಇದೀಗ ತಾವು ವೀಕ್ಷಿಸುತ್ತಿರುವಂತೆ ಅಂಕುರಾರ್ಪಣೆಯ ಕಾರ್ಯಕ್ರಮವನ್ನು ಈ ಸಂದರ್ಭದಲ್ಲಿ ಅಂಕುರಾರ್ಪಣೆ ವೇದಿಕೆಯ ಮೇಲೆ ಕೈಗೊಂಡು ನವಗ್ರಹಗಳ ಅನುಗ್ರಹ, ದಿಕ್ಪಾಲಕರುಗಳ ಪೂಜನೆ, ಬ್ರಹ್ಮಾದಿ ದೇವತೆಗಳ ಆವಾಹನೆ, ಹೀಗೆ ಅನೇಕ ವಿಧವಾದಂತಹ ಕಾರ್ಯವನ್ನು ನಿರ್ವಹಿಸುತ್ತಾರೆ. ದೇವತೆಗಳೆಲ್ಲರಿಗೂ ಅಧಿಪತಿಯಾದ ಪರಮಾತ್ಮನ ಕಲ್ಯಾಣೋತ್ಸವದಲ್ಲಿ ಯಾವುದೋ ಒಂದು ರೀತಿಯಲ್ಲಿ ದೇವತೆಗಳು ಆಗಮಿಸಿ ಭಗವಂತನ ಸೇವಾ ಸೌಭಾಗ್ಯವನ್ನು ಪಡೆಯುತ್ತಾರೆ. ದೇವತೆಗಳಿಗೂ ಕೂಡ ಭಗವಂತನನ್ನು ಆರಾಧಿಸುವುದು ಅತ್ಯಂತ ಆನಂದದಾಯಕವಾದ ವಿಷಯವಾಗಿದೆ. ಈ ಶುಭ ವೇಳೆಯಲ್ಲಿ ಆ ಪರಮಾತ್ಮನ ದಿವ್ಯವಾದಂತಹ ಒಂದು ಪ್ರಕ್ರಿಯೆಯನ್ನು ವೀಕ್ಷಿಸುತ್ತಾ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದ ರಮಣೀಯತೆಯನ್ನು ಆಸ್ವಾದಿಸೋಣ. ಶ್ರೀ ವೆಂಕಟಾಚಲಾಧೀಶ್ವರನ ಪರಿಪೂರ್ಣವಾದ ಅನುಗ್ರಹ ವಿಶೇಷಗಳನ್ನು ವೀಕ್ಷಿಸುತ್ತಾ. ಶ್ರೇಯಃಕಾಂತನ ಪರಿಪೂರ್ಣವಾದ ಅನುಗ್ರಹವನ್ನು ಪಡೆದು ನಾವೆಲ್ಲರೂ ಕೂಡ ಆನಂದವನ್ನು ಅನುಭವಿಸೋಣ. ಪಾವನಮೂರ್ತಿಯಾದಂತಹ ಶ್ರೀ ಶ್ರೀನಿವಾಸನ ಕಲ್ಯಾಣೋತ್ಸವ ನಮಗೆಲ್ಲರಿಗೂ ಆನಂದದಾಯಕವಾಗಿ ಭಕ್ತಿ ಭುಕ್ತಿಗಳನ್ನು ಕೊಡುವ ರೀತಿಯಲ್ಲಿ ಸಮಸ್ತ ಅರಿಷ್ಟಗಳನ್ನು ದೂರಗೊಳಿಸುವ ರೀತಿಯಲ್ಲಿ ನಡೆಯುತ್ತಿದೆ. ಪರಮಾತ್ಮನು ಅನೇಕ ವಿಧವಾದ ಕ್ಲೇಶಗಳನ್ನು ಕ್ಷಣಾರ್ಧದಲ್ಲಿ ನೀಗಿಸಬಲ್ಲನು. ಹೇಗೆ ಸೂರ್ಯನು ತನ್ನ ಉದಯದ ಮೂಲಕ ಪ್ರಾಣಿಗಳಲ್ಲಿ ಇರುವಂತಹ ಎಲ್ಲ ವಿಧವಾದ ಭಯವನ್ನು ಒಂದೇ ಕ್ಷಣದಲ್ಲಿ ನಿವಾರಿಸಬಲ್ಲನು, ಅದೇ ರೀತಿಯಲ್ಲಿ ಪರಮಾತ್ಮನು ಕೂಡ ನಮ್ಮೆಲ್ಲರ ಕಷ್ಟಗಳನ್ನು ಒಂದೇ ಕ್ಷಣದಲ್ಲಿ ನೀಗಿಸಬಲ್ಲನು. ಕುಚೇಲನಾಗಿದ್ದಂತಹ ಸುಧಾಮನನ್ನು ಪರಮಾತ್ಮ ಒಂದೇ ಕ್ಷಣದಲ್ಲಿ ಐಶ್ವರ್ಯವಂತನನ್ನಾಗಿ ಮಾಡಿದ್ದನ್ನು ನಾವು ಕಾಣಬಹುದು. ಆ ರೀತಿಯ ಸಾಮರ್ಥ್ಯ ಪರಮಾತ್ಮನಿಗಿದೆ ಎನ್ನುವುದನ್ನು ಸ್ಮರಿಸುತ್ತಾ ಮುಂದೆ ನಡೆಯುವ ರಕ್ಷಾಸೂತ್ರ ಬಂಧನಕ್ಕೆ ಸಂಬಂಧಪಟ್ಟ ಪೂಜಾವಿಧಿಯನ್ನು ವೀಕ್ಷಿಸುತ್ತೀರಿ. ಶ್ರೀನಿವಾಸನು ನಮಗೆಲ್ಲರಿಗೂ ಸದಾ ರಕ್ಷಕನಾಗಿರಲಿ, ಕಷ್ಟಗಳಿಂದ ನಮ್ಮನ್ನು ಪಾರು ಮಾಡಲಿ. ಸದಾ ಪರಮಾತ್ಮನ ಧ್ಯಾನ ನೆನಪು ಮಾಸದಿರಲಿ. ಶೇಷಾಯ ನಮಃ. ಪಾದ್ಯಂ ಸಮರ್ಪಯಾಮಿ, ಅರ್ಘ್ಯಂ ಸಮರ್ಪಯಾಮಿ, ಆಚಮನೀಯಂ ಸಮರ್ಪಯಾಮಿ, ಪುಣ್ಯಪುಷ್ಪೈಃ ಪೂಜಯಾಮಿ, ಗುಡೋಪಹಾರಂ ನಿವೇದಯಾಮಿ, ತಾಂಬೂಲಂ ಸಮರ್ಪಯಾಮಿ. ಶೇಷಾಯ ನಮಃ. ಸರ್ವೋಪಚಾರಾನ್ ಸಮರ್ಪಯಾಮಿ. ಓಂ ಸ್ವಸ್ತಿ ನೋ ಮಿಮೀತಾಮಶ್ವಿನಾ ಭಗ ಸ್ವಸ್ತಿ ದೇವ್ಯರಿತಿನ ನರ್ಮಣಃ ಸ್ವಸ್ತಿ ಪೋಷಾ ಅಸುರೋ ದದಾತನ ಸ್ವಸ್ತಿ ದ್ಯಾವಾ ಪೃಥಿವೀ ಸುಚೇತನಾ ಸ್ವಸ್ತಯೇ ವಾಯುಪಪ್ರವಾಮಹೇ ಸೋಮಂ ಸ್ವಸ್ತಿ ಭುವನಸ್ಯ ಸ್ಪತಿಃ ಬೃಹಸ್ಪತಿಂ ಸರ್ವಗಣಂ ಸ್ವಸ್ತಯೇ ಸ್ವಸ್ತಯ ಆದಿತ್ಯಾಶೋ ಭವಂತರಃ ವಿಶ್ವೇ ದೇವಾನೋ ಅದ್ಯಾ ಸ್ವಸ್ತಯೇ ವೈಶ್ವಾನರೋ ವಸುರಗ್ನಿ ಸ್ವಸ್ತಯೇ ದೇವಾ ಅವಂತೃಭುವ ಸ್ವಸ್ತಯೇ ಸ್ವಸ್ತಿ ನೋ ರುದ್ರಃ ಪಾತುಂ ಹಾಸಃ ಸ್ವಸ್ತಿ ಮಿತ್ರಾವರುಣ ಸ್ವಸ್ತಿ ಪದ್ಯೇ ರೇವತೀಂ ಸ್ವಸ್ತಿ ನ ಇಂದ್ರಶ್ಚಾಗ್ನಿಶ್ಚ ಸ್ವಸ್ತಿ ನೋ ಅರ್ಧೇ ಕೃತೀಂ ಸ್ವಸ್ತಿ ಪಂಥಾಮನುಚರೇಮ ಸೂರ್ಯ ಚಂದ್ರಮಸಾ ಆವಿಮಾಂ ಪುನರ್ದತ್ತಾಗ್ನತಾ ಸಂಗಮೇಮಹಿ ಸ್ವಸ್ತ್ಯನಂತಾರ್ಕ್ಷಮನಿಷ್ಠನೇಮಿನ್ ಮಹದ್ಭೋ तं ವಾಯಸಂ ದೇವತಾನಾಂ असुरग्नमिन्द्रसगं समुत्सु बृहज्जु सोनारु विवारुहेम अंहोम च माङ्गिरसङ्गयं च स्वस्त्या आत्रेयं मनसा ततार्क्ष्यं प्रेतपाणिशरणं प्रपद्ये स्वस्ति भाजे स्वभयन्नो अस्तु शुभागं ಶುಭಂ. ಕಲ್ಯಾಣೋತ್ಸವದ ವೇಳೆಯಲ್ಲಿ ರಕ್ಷಾಬಂಧನ ಪ್ರಕ್ರಿಯೆ ಪ್ರಾರಂಭವಾಗಿದೆ. ಶುಭಕರನಾದಂತಹ ಪರಮಾತ್ಮನು ಈ ಸಂದರ್ಭದಲ್ಲಿ ಭಕ್ತಜನರಿಗೆ ಸರ್ವವಿಧವಾದ ಶುಭಗಳನ್ನು ಅನುಗ್ರಹಿಸುತ್ತಾ ವಿರಾಜಮಾನನಾಗಿ ರಕ್ಷಾಸೂತ್ರಗಳ ಧಾರಣೆಗಾಗಿ ಸಿದ್ಧನಾಗಿದ್ದಾನೆ. ಕಲಿಯುಗದ ಭಕ್ತಜನರ ಭಾಗ್ಯವಾಗಿ ತಿರುಮಲ ಕ್ಷೇತ್ರದಲ್ಲಿ ಒಡಮೂಡಿರುವಂತಹ ಪರಮಾತ್ಮನು ಇದೀಗ ಈ ವಿಗ್ರಹದಲ್ಲಿ ತನ್ನ ಸಮಸ್ತ ಗುಣಗಳೊಂದಿಗೆ ವಿರಾಜಮಾನನಾಗಿ ಭಕ್ತಜನ ಸಂದೋಹಕ್ಕೆ ಆನಂದವನ್ನು ಉಂಟುಮಾಡುತ್ತಾ ಭಕ್ತರು ಒದಗಿಸಿಕೊಡುವಂತಹ ಸೇವೆಗಳನ್ನು ಸ್ವೀಕರಿಸುತ್ತಾ ಸರ್ವರನ್ನು ಅನುಗ್ರಹಿಸುತ್ತಾನೆ. ಇದೀಗ ಭಗವಂತನ ಕರಚರಣಾದಿಗಳನ್ನು ಆರಾಧಿಸಿ ಪಂಚಪಾತ್ರೆಗಳನ್ನು ಅಭಿಮಂತ್ರಿಸಿ ಭಗವಂತನ ಸೇವಾವಿಧಿಗೆ ಬಳಸುತ್ತಾರೆ. ಕಲ್ಯಾಣೋತ್ಸವದ ಶುಭ ವೇಳೆಯಲ್ಲಿ ಭಗವಂತನಿಗೆ ಅರ್ಘ್ಯಪಾದ್ಯಾದಿ ಸೇವಾವಿಧಿಗಳನ್ನು ಈ ಸಂದರ್ಭದಲ್ಲಿ ಒದಗಿಸುವುದನ್ನು ನಾವು ಕಾಣಬಹುದು. ಆ ರೀತಿಯಾಗಿ ಆ ಪರಮಾತ್ಮನ ಸೇವೆ ಪ್ರಾರಂಭವಾಗಿ ಜಗದೊಡೆಯನಾದಂತಹ ಪರಮಾತ್ಮನನ್ನು ನಾವು ಈ ಸಂದರ್ಭದಲ್ಲಿ ಆಶ್ರಯಿಸುತ್ತಾ ಅರ್ಘ್ಯಪಾದ್ಯಾದಿ ಸೇವಾವಿಧಿಗಳನ್ನು ಈ ಸಂದರ್ಭದಲ್ಲಿ ಬೇರೆ ಬೇರೆ ಪಾತ್ರಗಳಿಂದ ಸ್ವೀಕರಿಸಿ ಆ ಭಗವಂತನಿಗೆ ನಿವೇದಿಸುತ್ತಾರೆ. ಆ ಪರಮಾತ್ಮನು ಭಕ್ತರಿಗೆ ಸುಲಭನಾಗಿದ್ದಾನೆ. ಭಕ್ತರು ಭಕ್ತಿಪೂರ್ವಕವಾಗಿ ಮಾಡುವ ಯಾವೊಂದು ಸೇವೆಯನ್ನು ಸಂತೋಷದಿಂದ ಸ್ವೀಕರಿಸುತ್ತಾನೆ. ಯಾವ ವಿಧವಾಗಿಯೂ ಕೂಡ ಭಕ್ತರಿಗೆ ಯಾವ ವಿಧವಾದಂತಹ ಕ್ಲೇಶಗಳು ಬರದೇ ಇರುವಂತೆ ರಕ್ಷಣೆಯಾಗಿ ಕವಚವಾಗಿ ಸದಾ ಸರ್ವದಾ ಸಂಸಿದ್ಧನಾಗಿರುತ್ತಾನೆ. ಪರಮಾತ್ಮನು ಭಕ್ತ ರಕ್ಷಣೆಯ ದೀಕ್ಷೆಯನ್ನು ಹೊತ್ತಿದ್ದಾನೆ. ಮಮ ಪ್ರಾಣವಾಹಿ ಪಾಂಡವಾಹ ಎನ್ನುವ ಮಾತು ಮಹಾಭಾರತದಲ್ಲಿರುವಂತೆ ಧರ್ಮಿಷ್ಠರಾಗಿರುವಂತಹ ಪಾಂಡವರು ತನಗೆ ಪ್ರಾಣಭೂತರಾಗಿರುವವರು, ಅವರ ರಕ್ಷಣೆಗಾಗಿ ಹಗಲಿರುಳು ಭೇದವಿಲ್ಲದೆ ರಕ್ಷಕನಾಗಿರುತ್ತೇನೆ ಎನ್ನುವಂತಹ ರೀತಿಯಲ್ಲಿ ಆಶ್ರಿತರನ್ನು ರಕ್ಷಿಸುವುದಕ್ಕೆ ಸದಾ ಸನ್ನದ್ಧನಾಗಿರುತ್ತಾನೆ. ಆದ್ದರಿಂದ ಪರಮಾತ್ಮನು ಸಮಸ್ತ ಜಗತ್ತಿಗೆ ಬೇಕಾದಂತಹ ಪ್ರತಿಯೊಂದನ್ನು ಆಯಾ ಕ್ಷಣದಲ್ಲಿ ಒದಗಿಸುತ್ತಾ ಈ ಜಗತ್ತಿಗೆ ತಂದೆಯಾಗಿದ್ದಾನೆ. ಆದ್ದರಿಂದ ಪೋಷಣೆಯ ದೃಷ್ಟಿಯಲ್ಲಿ ಪರಮಾತ್ಮನು ಮಾಡುವಂತಹ ಸೇವೆ, ಆ ಪರಮಾತ್ಮನು ಮಾಡುವಂತಹ ಅನುಗ್ರಹ ಅತ್ಯಂತ ವಿಶೇಷವಾದದ್ದು. ಭಗವಂತನು ಕೊಡುವುದಕ್ಕಿಂತಲೂ ನಾವು ಹೆಚ್ಚು ಕೊಡಲು ಸಾಧ್ಯವಿಲ್ಲ. ಈಶಾವಾಸ್ಯಮಿದಂ ಸರ್ವಂ ಎನ್ನುವ ರೀತಿಯಲ್ಲಿ ಭಗವಂತನಿಗಿಂತಲೂ ಭಿನ್ನವಾದದ್ದು ಏನೂ ಇಲ್ಲದೇ ಇರುವುದರಿಂದ ಕೆರೆಯ ನೀರನ್ನು ಕೆರೆಗೆ ಚೆಲ್ಲಿ ಎನ್ನುವ ರೀತಿಯಲ್ಲಿ ಆ ಭಗವಂತನು ಕೊಟ್ಟಿದ್ದನ್ನು ಭಗವಂತನಿಗೆ ಸಮರ್ಪಿಸುವುದೇ ಪ್ರಧಾನವಾದಂತಹ ಕರ್ತವ್ಯವಾಗಿದೆ. ಇದು ಪರಮಾತ್ಮನದ್ದು ಎನ್ನುವ ಭಾವದಿಂದ ಕೃತಜ್ಞತೆಯಿಂದ ಸ್ವೀಕರಿಸುವುದೇ ಮಹತ್ವಪೂರ್ಣವಾದ ವಿಷಯವಾಗಿದೆ. ಆದ್ದರಿಂದ ಆ ಪರಮಾತ್ಮನ ದಿವ್ಯವಾದ ಅನುಗ್ರಹವನ್ನು ಸದಾ ಪಡೆದು ನಾವೆಲ್ಲರೂ ಧನ್ಯರಾಗಿ ವೈಕುಂಠಮೂರ್ತಿಯಾದಂತಹ ಶ್ರೀನಿವಾಸನ ಅನುಗ್ರಹವನ್ನು ಪಡೆಯೋಣ. ಶ್ರೀದೇವಿ ಭೂದೇವಿ ಸಮೇತನಾಗಿ ಸಪರಿವಾರವಾಗಿ ವಿಶ್ವಕ್ಸೇನಾದಿ ಗಣಗಳನ್ನು ಕೂಡಿಕೊಂಡು ತಿರುಮಲ ಕ್ಷೇತ್ರದಲ್ಲಿ ಭಗವಂತ ಆಸೀನನಾಗಿದ್ದಾನೆ. ಸಮಸ್ತ ಭಕ್ತಜನರಿಗೆ ಸರ್ವ ವಿಧವಾದಂತಹ ಅನುಗ್ರಹವನ್ನು ಮಾಡುತ್ತಿದ್ದಾನೆ. ಅಂತಹ ಲೋಕ ಕಲ್ಯಾಣಕಾರಕನಾದ ಪರಮಾತ್ಮನನ್ನು ಕಲ್ಯಾಣ ಚಕ್ರವರ್ತಿ ಎಂದು ಕರೆದಿದ್ದಾರೆ. ಒಳಿತನ್ನು ಮಾಡುವಲ್ಲಿ ಭಗವಂತನಿಗೆ ಸಾಟಿಯಾಗಿರುವವರು ಯಾರೂ ಇಲ್ಲ. ನಿಷ್ಕಾರಣವಾಗಿ ಜೀವಿಗಳನ್ನು ರಕ್ಷಿಸುತ್ತಿರುತ್ತಾನೆ. ಪರಮಾತ್ಮನು ಯಾವ ಪ್ರತಿಫಲವನ್ನೂ ಬೇಡದೇ ಇದ್ದರೂ ಭಕ್ತರು ಭಕ್ತಿಯಿಂದಲೂ ಶ್ರದ್ಧೆಯಿಂದಲೂ ಭಗವಂತನ ಸೇವೆಗೆ ಮುಂದಾಗುತ್ತಾರೆ. ಎಲ್ಲವನ್ನೂ ಕೊಡುವಂತಹ ಪರಮಾತ್ಮನಿಗೆ ಯತ್ಕಿಂಚಿತ್ ಕೊಡುವಂತಹ ಒಂದು ಆಲೋಚನೆಯೇ ಅದರ ಹಿನ್ನೆಲೆಯಲ್ಲಿ ಪ್ರೇರಣೆಯಾಗಿದೆ. ಆ ರೀತಿಯಲ್ಲಿ ಸಮಸ್ತ ಜೀವ ಜಗತ್ತನ್ನು ತನ್ನ ಚಿಚ್ಚಕ್ತಿಯಿಂದ ಮುಂದೆ ನಡೆಸುವಂತಹ ಪರಮಾತ್ಮನನ್ನು ಸ್ಮರಿಸುತ್ತಾ ಕೃತಜ್ಞತೆಯಿಂದ ಭಗವಂತನಿಗೆ ನಮಸ್ಕರಿಸಿದವರು ಧನ್ಯರು. ಆದ್ದರಿಂದ ವರ್ಷಿಷ್ಠಾಂತೆ ನಮ ಉಕ್ತಿಂ ವಿಧೇಮ ಎನ್ನುವ ರೀತಿಯಲ್ಲಿ ನಾನು ನಿನಗೆ ಬಾಗಿದ್ದೇವೆ ಎನ್ನುವ ಭಾವವನ್ನು ಹೊಂದಿರುವುದೇ ಎಲ್ಲದಕ್ಕಿಂತಲೂ ಹೆಚ್ಚಿನದಾದದ್ದು. ಆದ್ದರಿಂದ ಅಂತಹ ಪರಮಾತ್ಮನನ್ನು ಪ್ರಾರ್ಥಿಸಿ ಮುಂದೆ ನಡೆಯುವ ಅಗ್ನಿ ಪ್ರತಿಷ್ಠಾಪನಾದಿ ವಿಧಿಗಳನ್ನು ವೀಕ್ಷಿಸೋಣ. ಇದೀಗ ಅಗ್ನಿ ಪ್ರತಿಷ್ಠಾಪನಾ ಕಾರ್ಯವನ್ನು ಅರ್ಚಕರು ಕೈಗೊಳ್ಳುತ್ತಿದ್ದಾರೆ. श्री श्रीनिवास स्वामिनः वैवाहिक महोत्सव कर्मणि आघार कर्म करिष्ये। ओम ये तोन्विन्द्रं स्थल स्वाम शुद्धं शुद्धेन श्याम्ना शुद्धैरुक्तैर्वा आवृद्ध्वांशं शुद्ध आशीर्वान् ममत्वम् इन्द्रशुद्धो न आगहि शुद्ध शुद्धाभिरोतिभिः शुद्धो रयिं निधा आरया शुद्धो मम सौम्यः इन्द्रशुद्धो हिनो औरयिं शुद्धो रत्ना आन दाशुषे शुद्धो व्रत्राण जिज्ञसे शुद्धो वाजं शिशाशसि मयि देवाद्रविणमाय जनता मय्यासीरस्तु मयि देवहूतिः दैव्याहोता रावणशन्त पूर्वेरिष्टास्याम तन्वा सुवीरा आह मक्षं यजन्तु मम यानि हव्याकूतिः सत्या मनसो मे अस्तु। ये नो मानिका आं कतमर्चनाहं विश्वे देवासो अधिवोचतामि दैवी षड्वीर्णः विश्वे देवासैह वीरयद्वं माहास्मैमातनोभिर्मारदामद्विषदे सोमराजन् अग्निर्मन्यं प्रदरदन् पुरस्तादब्धो गोपाः परिपाहिनस्त्वं प्रत्यञ्चो यन्त निकतः पुनस्ते मैषा आं चित्तं प्रबुधा विनेशद उद्धन्यमानमस्य अमेद्यमपपाप्मानं यजमानस्य हन्तो शिवानस्सन्ति परितिषष्ठतः माता पृथिवीतोकशाता। ॐ जातवेदो भुवनस्य रेत ईसिञ्चतपसो यज्जनिष्यते अग्निमश्वत्थातरिहव्यवाहगुं शमी गर्भाज्जनयन्योमयो भूः घृतप्रतीको घृत्यो निरग्निघृतैः समिद्धो घृतमस्यान्नं घृतप्रशस्वासरितो वहन्ति घृतं पिबन् सुयुजा यक्षदेवान् आयुर्दा अग्ने हविषो जुषानो घृतप्रतीको घृत्यो निरेधि घृतं पत्रमभिरक्षतादिमम् उपावरोह जातवेदः पुनश्चं देवेभ्यो हव्यं वहनः प्रजानन् आयुः प्रजागं रयिमस्मासु देक्षतश्रोदीधिनो द्रोणे अर्तेन मन्यस्वा अनुमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसवितप्रसवा। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवह सबुध्न्यापमास्सविष्टास्सतश्चयो निमथतश्ववः। ॐ भूर्ब्रह्माणमावाहयामि प्रजापतिमावाहयामि पितामहमावाहयामि हिरण्यगर्भमावाहयामि ब्रह्मणे नमः। इदमासनम्। ॐ सोमो धेनगुं सोमो अर्वन्तमाशगुं सोमो वीरं कर्मण्यदधातु साधन्यं विदज्जगुं सवें पितश्रवणं यो ददाश तस्मै। ॐ भूः सोमावाहयामि यज्ञाङ्गमावाहयामि इन्दुमावाहयामि चन्द्रमावाहयामि सोमस्य इदमासनम्। ॐ ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवता वर्धयत्वं नाकस्य पृष्ठे यजमानो अस्तु सप्तर्षीनागुं सुकृतामित्रलोकस्तत्प्रेमं यज्ञमिजमानं च देहि। ॐ प्रोक्ष सोमं प्रोक्षिष्यामि प्रोक्षयज्ञं देवता वर्धयत्वं नाकस्य पृष्ठे यजमानो अस्तु सप्तर्षीनागुं सुकृतामित्रलोकस्तत्प्रेमं यज्ञमिजमानं च देहि। ॐ प्रोक्ष पवित्रे एस्तो वैष्णव्येस्तो यज्ञये एस्तो वायुभूतेस्तो विष्णोर्मनसा पोतेस्तो यज्ञस्य पावनेस्तः परशुर पवित्रे एस्तो वैष्णव्यो यज्ञस्य पावनेस्तः पृथिव्यै त्वा आपोषाय त्वा स्वाहा देवेभ्यः विष्णोस्तुपोऽसि। श्रुतासि घृतासि ध्रुवासि तरुणासि अनया पृथिव्यापो गृहीष्यामि। सवो गृह्णातु संविशन्तां देवीर्विशः पात्रेण देवयज्ञायै शरदारं वसूनां पवित्रमसहस्रदारं ब्रह्मन् प्रोक्षिष्यामि ब्रह्मन्नपः प्रणयिष्यामि यजमानवाचं यच्च प्रणययज्ञं देवता वर्धयत्वं नाकस्य पृष्ठे यजमानोऽस्तु सप्तर्षीनागुं सुकृतामित्रलोकस्तत्रेमं यज्ञमिजमानं च देहि। ॐ प्रणय सोमापः प्रणयिष्यामि यजमानवाचं यच्च प्रणययज्ञं देवता वर्धयत्वं नाकस्य पृष्ठे यजमानोऽस्तु सप्तर्षीनागुं सुकृतामित्रलोकस्तत्रेमं यज्ञमिजमानं च देहि। ॐ प्रणय गोवो युनक्तु सवो युनक्तु संविशन्तां देवीर्विशः पात्रेण देवयज्ञायै दक्षिणप्रदो ब्राह्मणेन तीर्थेन। ॐ प्रजापतिमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोमावाहयामि अग्निमावाहयामि सोमावाहयामि अग्निसोमामावाहयामि प्रजापतिमावाहयामि इन्द्रमावाहयामि वसूनावाहयामि मरुत आवाहयामि रुद्राणावाहयामि अपोपस्पृश्या श्रीमहाविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनमावाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षदेवता सोमावाहयामि औपासनयज्ञमावाहयामि यज्ञदेवते विश्वेभ्यो देवे विश्वान् देवानावाहयामि सर्वदेवानावाहयामि आद्यभागे प्रजापतये जुष्टनिर्वपामि इन्द्राय जुष्टनिर्वपामि अग्नये जुष्टनिर्वपामि सोमाय जुष्टनिर्वपामि अग्नये जुष्टनिर्वपामि सोमाय जुष्टनिर्वपामि अग्निसोमाभ्यां जुष्टनिर्वपामि प्रजापतये जुष्टनिर्वपामि इन्द्राय जुष्टनिर्वपामि वसुभ्यो जुष्टनिर्वपामि मरुभ्यो जुष्टनिर्वपामि रुद्रेभ्यो जुष्टनिर्वपामि अपस्पृश्यां श्रीमहाविष्णवे जुष्टनिर्वपामि बृहस्पतये जुष्टनिर्वपामि मित्राय जुष्टनिर्वपामि वरुणाय जुष्टनिर्वपामि आदित्येभ्यो जुष्टनिर्वपामि अश्विभ्यां जुष्टनिर्वपामि पूष्णे जुष्टनिर्वपामि कक्षाय जुष्टनिर्वपामि कक्षदेवता सोमाय जुष्टनिर्वपामि औपासनयज्ञाय जुष्टनिर्वपामि यज्ञदेवते विश्वेभ्यो देवेभ्यो जुष्टनिर्वपामि सर्वदेवेभ्यो जुष्टनिर्वपामि आद्यं तृप्यधिष्ठयामि चरं तृप्यधिष्ठयामि अग्ने ज्योतिरसि समितसि स्वाहा अन्तरितगुं रक्षो अन्तरितारातयः प्रत्युष्टगुं रक्षो प्रत्युष्टारातयः चित्पतिस्थापनात् तच्चिद्रेण पवित्रेण वसो सूर्यस्य रश्मि स्वाहा। देवस्त्वाक्पतिस्त्वापणात्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मि विस्वाहा देवस्त्वा सवितापणात्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मि विस्वाहा मूलाग्राभ्यां घृतस्पर्शयित्वा अभ्यर्च्य अक्षता आद्य चेरुभिः इंद्राय नमः, अग्नये नमः, यमाय नमः, हृदये नमः, वरुणाय नमः, वायवे नमः, कुबेराय नमः, ईशानाय नमः, अग्निपुरुषाय नमः, जातवेदसे नमः, उत्तमः अजिरप्रभवे नमः, अग्निपुरुषाय नमः, वैश्वानराय नमः। हरितेन मन्यस्व, अनुमतेन मन्यस्व, सरस्वतेन मन्यस्व, देवसवितः प्रसवाम्। ॐ षष्टिशतसहस्र ॐ षष्टिशतसहस्रान्येतमक्षितमद्भुतमानय अयन्त इद्म आत्मा जातवेदस्तेनेध्यस्व वर्धस्व चेद्धवर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेनान्नाद्येन समेधय स्वाहा। वायुव्यादाग्नयान्तं स्वाहा, नैऋत्यादिशानान्तं स्वाहा, प्रजापतये स्वाहा, इंद्राय स्वाहा, अग्नये स्वाहा, सोमाय स्वाहा, अग्नये स्वाहा, सोमाय स्वाहा, अग्निसोमाभ्याहु स्वाहा, प्रजापतये स्वाहा, इंद्राय स्वाहा, वसुभ्य स्वाहा, मरुभ्य स्वाहा, रुद्रेभ्य स्वाहा, अपोपस्पृश्य श्री महाविष्णवे स्वाहा, बृहस्पतये स्वाहा, मित्राय स्वाहा, वरुणाय स्वाहा, आदित्येभ्य स्वाहा, अश्विभ्यां स्वाहा, पूष्णे स्वाहा, कक्षाय स्वाहा, कक्षदेव सोमाय स्वाहा, औपासनयज्ञाय स्वाहा, यज्ञदेवेभ्यो विश्वेभ्यो देवेभ्य स्वाहा, सर्वदेवेभ्य स्वाहा। ओम भू स्वाहा, ओम भुव स्वाहा, ओम शिव स्वाहा, ओम भूर्भुव स्व स्वाहा। अरदेन्वमग्स्ताः, अनुमतेन्वमग्स्ताः, सरस्वतेन्वमग्स्ताः, देवसवितप्रासावीः। ओम भू श्री श्रीनिवास स्वामिनः वैवाहिक महोत्सव कर्मणि आघारान्ते सर्वदोष प्रायश्चित्तार्थम् अतो देवादि वैष्णव होमं करिष्ये। अरदेन मन्यस्व, अनुमतेन मन्यस्व, सरस्वतेन मन्यस्व, देवसवितप्रसवाम्। ओम अतो देवा अवन्तनो यतो विष्णुर्वचक्रमे पृथिव्याः सप्तधामभिः स्वाहा। इदं विष्णुर्वचक्रमे त्रेधानतदेपदं समूढमस्य भागं सरे स्वाहा। त्रीणि पदा विचक्रमे विष्णुर्गोपाधाभ्यः ततो धर्माणि धारयन् स्वाहा। विष्णोः कर्माणि पश्यत यतो व्रतानि पश्पशे इन्द्रस्य युज्य शखा स्वाहा। तद्विष्णोः परमं पदकं सदा पश्यन्तु शौरयः। दिवि वचक्षुरारदग् स्वाहा। तद्विप्रासो विपन्यवो जाग्रवागुं सस्समिन्दते विष्णोर्यत्परं मदग् स्वाहा। ओम भू स्वाहा, ओम भूं भुव स्वाहा, ओं शिव स्वाहा, ओम भूर्भुव स्व स्वाहा। हृदयन्वमग्स्ताः, अनुमतेन्वमग्स्ताः, सरस्वतेन्वमग्स्ताः, देवसवितप्रासावीः। మీకు మిక్కిలి వేడుకలెల్ల కైకొని నేమెల్ల చూడగంటి మిగదే మీకు మీకు నమరును మిక్కిలి వేడుకలెల్ల కైకొని నేమెల్ల చూడగంటి మిగదే మీకు మీకు నమరును మిక్కిలి వేడుకలెల్లా. ಸಿಂಗಾರರಾಯಡುಗದೆ ಚಿತ್ತಜ ಗುರುಡುಗದೆ ಸಿಂಗಾರರಾಯಡುಗದೆ ಚಿತ್ತಜ ಗುರುಡುಗದೆ ಅಂಗವಿಂಚಿ ನಿನ್ನು ಪೆಂಡ್ಲಾಡಿನವಾಡು ಸಿಂಗಾರರಾಯಡುಗದೆ ಚಿತ್ತಜ ಗುರುಡುಗದೆ ಅಂಗವಿಂಚಿ ನಿನ್ನು పెండ్లాడినవాడు బంగారు పతిమవు పాలవెల్లి కూతురవు బంగారు పతిమవు పాలవెల్లి కూతురవు అంగన నీవు దేవులవైతివిగదే అంగన నీవు దేవులవైతివిగదే మీకు మీకు నమరును మిక్కిలి వేడుకలెల్ల కైకొని నేమెల్ల చూడ. చూడగంటిమి గదే మీకు మీకు నమరును మిక్కిలి వేడుకలెల్లా. కాంచనపు దట్టివాడు కౌస్తుభంపు మణివాడు కాంచనపు దట్టివాడు కౌస్తుభంపు మణివాడు మంచితనమున నీకు మగడుగదేవాడు కాంచనపు దట్టివాడు కౌస్తుభంపు మణివాడు మంచితనమున నీకు మగడుగదేవాడు మించు సిరుల దానవు మేటి తమ్మిపై దానవు మించు సిరుల దానవు మేటి తమ్మిపై దానవు ఎంచగనితని ఉరము ఎక్కితివి గదవే ఎంచగనితని ఉరము ఎక్కితివి గదవే మీకు మీకు నమరును మిక్కిలి వేడుకలెల్ల కైకొని నేమెల్లా చూడగంటిమి గదే మీకు మీకు నమరును మిక్కిలి వేడుకలెల్లా. చేతులు నాల్గింటివాడు శ్రీ వెంకటేశ్వరుడు చేతులు నాల్గింటివాడు. అచింత్యాపరిమితశక్త్యా భ్రియమాణస్య మహాజలౌకస్య మధ్యే పరిభ్రమణమానానాం అనేక కోటి బ్రహ్మాండానామేకతమే పృథివ్యప్తేజో వాయువ్యాకాశాహంకార మహదవ్యక్తాక్ష సప్తావరణేరావృతే అస్మిన్ మహతి బ్రహ్మాండే ఆధారశక్తి శ్రీ వరాహ కూర్మానంతాష్టదిగ్గజోపరి ప్రతిష్ఠితానాం అతల వితల సుతల తలాతల రసాతల మహాతల పాతాళాఖ్య సప్తలోకానాం ఊర్ధ్వభాగే భూలోకే భువర్లోక సువర్లోక మహర్లోక జనోలోక తపోలోక సత్యలోకాఖ్య షణ్లోకానామదో భాగే మహానాళాయమానస్య ఫణిరాజస్య శేషస్య సహస్రపణామణిమండలమండితే ఐరావత పుండరీక వామన కుముదాంజన పుష్పదంత సార్వభౌమ సుప్రదీకాఖ్య అష్టదిగ్దండి షుండాత్తండోత్తంబితే అమరావతి తేజోవతి సంయమనే రక్షోవతి సింధుమతి గంధవత్యలకావతి యశోవతి త్యష్టదేవపురీ విరాజితే ఇంద్రాగ్నియమ నిరతి వరుణ వాయు కుబేర ఈశానాఖ్య అష్టలోకపాలక పరిపాలితే లోకాచలవలయితే లవణేక్షు శిరాసర్పిత దిక్షేర శుద్ధోదకాఖ్య సప్తార్ణవ ప్రవృతే జంబోప్లక్ష కుశక్రౌంచ శాకశాల్మలి పుష్కరాఖ్య సప్తద్వీపదీపితే మాహేంద్రమలయ మదృక్షవద్వింధ్య పారయాత్రాఖ్య సప్తకుల పర్వత విరాజితే భారత కిం పురుషహారీ లావత భద్రాశ్వకేతుమాల హిరణ్యకరమణక కురవర్షాఖ్య నవవర్షాణాం మధ్యే భరతవర్షే ఇంద్రకశేఖరుతామ్రగపున్నాగ గంధర్వ సౌమ్యవర్ణ భరతాఖ్య నవఖండానాం మధ్యే భరతఖండే మహాసరోరుహాకార 50 కోటి విస్తీర్ణ భూమండలే లక్షయోజన విస్తీర్ణ జంబోద్వీపే దండకారణ్యే ప్రజాపతి క్షేత్రే కర్మభూమౌ అవంతి కురుక్షేత్రాది సమభూమధ్యరేఖాయాः పూర్వదిగ్భాగే మేరోర్దక్షిణ దిగ్భాగే శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే సకల దేవతా సన్నిధౌ సకల జగత్రష్టుః మమ అనేక జన్మసు ఇహ జన్మని చ ఏతక్షణ పర్యంతం బాల్య యౌవన కౌమార వార్తకేషు రహసి ప్రకాశే చ ఆవృత్త అనావృత్త మహాపాతకాది వివిధేభ్యో మహాఘోరేభ్యో నరకేభ్యః ఉత్తీర్య తిలై సూర్యమండల పర్యంతం కృతరాశే వర్ష సహస్రావసానే ఏకైక తిలాపాకర్షణ క్రమేణ సర్వరాశ్యపసంహిత కాలే శ్రీహరిలోకే నివాస్యర్థం యవైశ్చంద్రమండల పర్యంతం కృతరాశే వర్ష సహస్రావసానే ఏకైక వాలుపాకర్షణ క్రమేణ సర్వరాశ్యపసంహిత కాలే బ్రహ్మలోకే నివాససిద్ధ్యర్థం త్రిగుణీకృత అగ్నిష్టోమ అతిరాత్రాప్తోర్యామ శాంతమన వాజపేయ పౌండరీకాది శతకృత పుణ్యపలావాప్యర్థం. ఆమోద ప్రమోద సమ్మోద వైకుంఠాక్షలోకేషు సాలోక్య సామీప్య సారూప్య సాయుధ్యమితి చతుర్విధ మోక్ష ఫలసిద్ధ్యర్థం శ్రీ లక్ష్మీనారాయణ ప్రీత్యర్థం కోటి చాతుర్లక్ష ప్రమాణేన వేదోక్త విధానేన నానావిధ మార్గేణ దివ్య వైదిక విధానేన శ్రీ వైఖానస భగవచ్శాస్త్ర ప్రకారేణ మరీచ్యుక్త ప్రకారేణ హేమాద్రి కన్యాదాన ఫలావాప్యర్థం కన్యాదానం కరిష్యే. అస్య శ్రీమదాదినారాయణస్య అనేక కోటి బ్రహ్మాండ నాయకస్య అనంత కళ్యాణ గుణగణ గాంభీర్యస్య దివ్యమంగళ విగ్రహస్య శంఖచక్ర గదా పద్మాంకిత కోటి సూర్య ప్రకాశస్య శ్రీమతో వైకుంఠనాయకస్య శ్రీమద్ వైఖానస భగవచ్శాస్త్ర ప్రకారేణ ఆంగీరస బారహస్పత్య భారద్వాజ త్రయారుషయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య పంచవిధ వ్యూహ విభేదేన ప్రవర్తమానస్య పరతత్వ విభవ వ్యూహ అర్చావతార రూపస్య శ్రీ మహావిష్ణోః పరబ్రహ్మణో నప్త్రే ఆంగీరస బారహస్పత్య భారద్వాజ త్రయారుషయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య జగత్కారణభూతస్య త్రిగుణాత్మకస్య మూల ప్రకృతి సుఖీయమానస్య శ్రీ మహావిష్ణోః పరవాసుదేవ శర్మణః పౌత్రాయ ఆంగీరస బారహస్పత్య భారద్వాజ త్రయారుషయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య సమస్త దేవతా నికుటమకుటమణిగణ విజృంభిత పాదారవిందస్య శ్రీ మహా అర్చావతార భగవత్ ప్రద్యుమ్నావతారస్య శ్రీ మహావిష్ణోః ఆదినారాయణ శర్మణః పుత్రాయ ఆంగీరస బారహస్పత్య భారద్వాజ త్రయారుషయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవాయ భక్తలోక పరిపాలనాయ కిరీటహారకేయూర దివ్యాభరణభూషితాయ దివ్యాలంకృతాయ దివ్యమాల్యోశోభితాయ దివ్యపీతాంబరధరాయ దివ్యావతారాయ ప్రపన్న పారిజాతాయ స్వర్ణగరుడ వాహనారూఢాయ అచింత్యాద్భుత నిశ్చయవ్వన స్వభావ లావణ్య తేజోరత్నాకరాయ అఖిల శాఖాధ్యాయినౌ అఖిల లోక పవిత్ర గోత్రాయ శ్రవణ నక్షత్రే మకర రాసౌ జాతాయ శ్రీ శ్రీనివాస స్వామి పరబ్రహ్మణే వరాయ ఋగ్యజుస్సామాథర్వణ సకల వేదాధ్యాయినీం భార్గవచ్యవనాప్నవ ఔరవ వైదుల పంచారుషయ ప్రవరాన్విత భార్గవసగోత్రోద్భవీం సర్వాలంకారవతీం సర్వసురాంగణ సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః వక్షస్థల నివాసినీం ఆనందగుణాత్మికాం మూల ప్రకృతి రూపాం భృగో సంకల్పతనయాం ఉత్తరాపల్గుని నక్షత్రే కన్యారాసో జాతాం శ్రీదేవీనాంని మిమాం కన్యాం దాస్యామి. ఋగ్యజుస్సామాథర్వణ సకల వేదాధ్యాయినీం కాశ్యపావత్సారణైద్రవత్రయారుషయ ప్రవరాన్విత కాశ్యపశగోత్రోద్భవీం సర్వాలంకారవతీం సురాంగణ సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః అత్యంత మనోహరీం అత్యంత సౌందర్యవతీం బహుశ్యామలాంగీం రేవతీ నక్షత్రే మీనరాసో జాతాం భూదేవీనాంని మిమాం కన్యాం దాస్యామి. కన్యాం కనక సంపన్నాం కనకాభరణైర్యుతాం దాస్యామి విష్ణవే తుభ్యం బ్రహ్మలోకజిగీషయాం కన్యాం సాలంకృతాం సాధ్వీం శీలాయ సుమేధసే ప్రేతోహం ప్రయష్యామి ధర్మకామార్థసిద్ధయే విశ్వంబర సర్వభూతాः సాక్షిణः సర్వదేవతాः ఇమాం కన్యే ప్రదాస్యామి ప్రీణాతు కమలాపతిః. కన్యాదాన ముహూర్తస్సు ముహూర్తో అస్తు. ಮಾಂಗಲ್ಯ ಪೂಜಾ ವಿಧಿ ಇದೀಗ ನೆರವೇರಿ ಬರುತ್ತಿದೆ. ಪರಮಾತ್ಮನ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದ ರಮಣೀಯ ಕಮನೀಯವಾದಂತಹ ಒಂದು ಸಂದರ್ಭ. ಪರಮಾತ್ಮನ ಈ ಕಲ್ಯಾಣೋತ್ಸವದಲ್ಲಿ ಮಾಂಗಲ್ಯ ಪೂಜೆಯನ್ನು ನಿರ್ವರ್ತಿಸಿ ಕಲ್ಯಾಣೋತ್ಸವದ ಕರ್ತೃಗಳಾಗಿ ಬಂದಿರುವ ಎಲ್ಲ ಭಕ್ತರಿಗೂ ಅವರವರ ಅಭೀಷ್ಟಗಳು ನೆರವೇರುವಂತೆ ಪರಮಾತ್ಮನನ್ನು ಪ್ರಾರ್ಥಿಸಲಾಗುತ್ತದೆ. ಪರಮಾತ್ಮನು ಏಕಕಾಲದಲ್ಲಿ ಎಲ್ಲ ಜೀವರುಗಳಿಗೂ ಬೇಕಾದುದನ್ನೇ ಒದಗಿಸಬಲ್ಲಂತಹ ವಿಶೇಷವಾದ ಸಾಮರ್ಥ್ಯವನ್ನು ಹೊಂದಿದವನು. ಆ ಪರಮಾತ್ಮನ ಸಾಮರ್ಥ್ಯ ಅಪಾರವಾದದ್ದು. ಕೋಟಿ ಕೋಟಿ ಜೀವರಾಶಿಗಳಿದ್ದರೂ ಕೂಡ ಅವರವರಿಗೆ ಬೇಕಾದುದನ್ನು ಆಯಾ ಕಾಲದಲ್ಲಿ ಒದಗಿಸಿಕೊಡುತ್ತಾ ಯಾವ ವಿಧವಾದಂತಹ ದೋಷವೂ ಅದರಲ್ಲಿ ನಡೆಯದೇ ಇರುವಂತೆ ನಿರ್ವಹಿಸಬಲ್ಲವನು ಪರಮಾತ್ಮ. ಆದ್ದರಿಂದ ಅಂತಹ ಪರಮಾತ್ಮನ ಮಹಿಮೆಯನ್ನು ಅರಿಯುವುದು ಕೂಡ ಮುಖ್ಯವಾದದ್ದು. ಭಗವಂತನ ಅರಿವೇ ಜ್ಞಾನ, ಆ ಜ್ಞಾನವೇ ಮೋಕ್ಷಕ್ಕೆ ಕಾರಣ. ಆದ್ದರಿಂದ ಆ ಪರಮಾತ್ಮನ ದಿವ್ಯತೆಯನ್ನು, ಭವ್ಯತೆಯನ್ನು, ವಿಸ್ತಾರವನ್ನು ಅರಿಯುವುದಕ್ಕೆ ನಮ್ಮ ಪ್ರಯತ್ನವನ್ನು ಮಾಡಲೇಬೇಕಾಗುತ್ತದೆ. ಅಜ್ಞಾನವನ್ನು ಹೋಗಲಾಡಿಸಿ ಜ್ಞಾನವನ್ನು ಕೊಡುವಂತೆ ಪರಮಾತ್ಮನಲ್ಲಿ ಪ್ರಾರ್ಥಿಸುವುದಷ್ಟೇ ಅಲ್ಲದೆ ಭಗವಂತನ ವಿಷಯಗಳನ್ನು ತಿಳಿಯಪಡಿಸುವಂತಹ ಗ್ರಂಥಗಳನ್ನು ಅಧ್ಯಯನ ಮಾಡುವುದು ಕೂಡ ಇದಕ್ಕೆ ಕಾರಣೀಭೂತವಾದದ್ದು. ಶ್ರೀಮದ್ ಭಾಗವತವು ಆ ಭಗವಂತನ ಗುಣಗಳೇನು, ಯಾವ ರೀತಿ ಪರಮಾತ್ಮನು ಭಕ್ತರನ್ನು ರಕ್ಷಿಸುತ್ತಾನೆ, ಅವನ ಭಕ್ತ ರಕ್ಷಣೆಯ ದೀಕ್ಷೆ ಎಷ್ಟು ಗಾಢವಾದದ್ದು, ಹೀಗೆ ಅನೇಕ ವಿಷಯಗಳನ್ನು ತಿಳಿಯಪಡಿಸುತ್ತದೆ ಉದಾಹರಣೆಗಳೊಂದಿಗೆ. ಅನೇಕ ಭಾಗವತೋತ್ತಮರನ್ನು ಪರಮಾತ್ಮ ಹೇಗೆ ರಕ್ಷಿಸಿದ್ದಾನೆ ಎನ್ನುವುದು ಕೂಡ ಅದರಲ್ಲಿ ಅಡಕವಾಗಿದೆ. ಆ ರೀತಿಯಾಗಿ ಆ ಪರಮಾತ್ಮನು ಸಮಸ್ತ ಭಕ್ತ ರಕ್ಷಕನಾಗಿ ಲೋಕವನ್ನು ಕಾಪಾಡುತ್ತಿದ್ದಾನೆ. ಮಾಂಗಲ್ಯ ಧಾರಣೆಯ ಮುಹೂರ್ತ ಸನ್ನಿಹಿತವಾಗಿದೆ. ಭಕ್ತ ಜನರೆಲ್ಲರೂ ಕೂಡ ಗೋವಿಂದನಾಮ ಸಂಕೀರ್ತನೆಯಲ್ಲಿ ಮುಳುಗಿದ್ದಾರೆ. ಜಗನ್ನಾಯಕನ ಕಲ್ಯಾಣ ಸಮಸ್ತ ಲೋಕಕ್ಕೆ ಶುಭದಾಯಕವಾಗಲಿ ಎಂದು ಈ ಸಂದರ್ಭದಲ್ಲಿ ಪ್ರಾರ್ಥಿಸುತ್ತಿದ್ದಾರೆ. ಸುಮುಹೂರ್ತದಲ್ಲಿ ಸಾವಧಾನ ಚಿತ್ತರಾಗಿ ಆ ಕಲ್ಯಾಣೋತ್ಸವದ ಮಂಗಳಮಯ ವೀಕ್ಷಿಸೋಣ. ಶ್ರೀದೇವ್ಯೈ ನಮಃ. ಮಾಂಗಲ್ಯಧಾರಣಂ ಕರೋಮಿ. मांगल्यं तन्तुनानेन लोकरक्षणहेतवे कण्ठे बध्नामि शुभगे रक्षत्वं भवनत्रयं। भूदेव्यै नमः। मांगल्यधारणं करोमि। मांगल्यधारणमुहूर्तस्य मुहूर्तो अस्तु। అంగరంగ వైభవాల ఆనందరూపుడవు బంగారు శ్రీనివాస మమ్మేలరా బంగారు శ్రీనివాస. అంగరంగ వైభవాల ఆనందరూపుడవు బంగారు శ్రీనివాస మమ్మేలరా బంగారు శ్రీనివాస. ఏకాంత వేళలో శ్రీకాంత చెంతలో రంగారు లీలలో శృంగార డోలలో ఏకాంత వేళలో శ్రీకాంత చెంతలో రంగారు లీలలో శృంగార డోలలో ఎప్పుడూ ఇంపారు ఏడు కొండల దొర ఎప్పుడూ ఇంపారు ఏడు కొండల దొర సుప్రభాత వేళాయే మగత నిదురయేలరా సుప్రభాత వేళాయే మగత నిదురయేలరా. అంగరంగ వైభవాల ఆనందరూపుడవు బంగారు. బంగారు శ్రీనివాస మమ్మేలరా బంగారు శ్రీనివాస. ఆ తూర్పు కొండలో సూర్యుడు కెంపులో ఓం ఇమం మే వరుణస్తుదేహ మజ్జాచమృడయాం త్వామవస్సురాచకే స్వాహ తత్వాయామి బ్రహ్మణా వందమానస్తదాశా ఆస్తే యజమానో హవిర్భిः అహేడమానో వరుణేహ భోజ్యరసగం సమాన ఆయుః ప్రమోషై స్వాహ తన్నో అగ్నే వరుణస్య విద్వాన్ దేవస్య హేడో వయాసశేష్టాः యజిష్టో వన్హితమస్సోచశానో విశ్వాన్ ద్వేషాగుం సుప్రం మధ్యస్మ స్వాహ తమగ్నే అయాస్యయాసన్ మనసా హితः అయాసన్ హవ్యమోహిషేయానో దేహి భేషజగ్ స్వాహ ఓం భూ స్వాహ ఓం భవ స్వాహ ఓం స్వ స్వాహ ఓం భోర్భువస్సువ స్వాహ వరదేన్వమగ్రస్తాः అనుమదేన్వమగ్రస్తాः సరస్వతేన్వమగ్రస్తాः దేవసవితప్రాసావీः శ్రీ శ్రీనివాసస్వామినः వైవాహిక మహోత్సవ కర్మణి హరిదేన మన్యస్వ హనుమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవితప్రసవాం ఓం ఇమాన్ లాజానావపామి సమృద్ధికరణాన్ మమ తృభ్యంత సంవదనాన్ తదగ్నిరనుమన్యతాం ఇయం నార్యుపభ్రూతే గ్నో లాజానావపంతి దీర్ఘాయురస్తు మే పతిరేదంతాన్ జ్ఞాతయో మమ స్వాహ. ఓం ఇమాన్ లాజానావపామి సమృద్ధికరణాన్ మమ తృప్యంతు సంవదనాన్ తదగ్నిరనుమన్యతాం ఇయం నార్యుపభ్రూతే గ్నో లాజానావపంతి దీర్ఘాయురస్తు మే పతిరేదంతాన్ జ్ఞాతయో మమ స్వాహ. ఓం ఇమాన్ లాజానావపామి సమృద్ధికరణాన్ మమ తృప్యంతు సంవదనాన్ తదగ్నిరనుమన్యతాం యం నార్యుపభ్రూతే గ్నో లాజానావపంతి దీర్ఘాయురస్తు మే పతిరేదంతాన్ జ్ఞాతయో మమ స్వాహ. ఓం ఇమాన్ లాజానావపామి సమృద్ధికరణాన్ మమ తృప్యంత సంవదనాన్ తదగ్నిరనుమన్యతాం యం నార్యుపభ్రూతే గ్నో లాజానావపంతి దీర్ఘాయురస్తు మే పతిరేదంతాన్ జ్ఞాతయో మమ స్వాహ. ఓం భూ స్వాహ ఓం భవ స్వాహ ఓం శివ స్వాహ ఓం భూర్భువస్వ స్వాహ హృదయన్వమగ్రస్తాహ హనుమతేన్వమగ్రస్తాహ సరస్వతేన్వమగ్రస్తాహ దేవసవితప్రాసావీः శ్రీ శ్రీనివాసస్వామినः వైవాహిక మహోత్సవ కర్మణి సర్వదోష ప్రాయశ్చిత్తార్థం అదో దేవాది వైష్ణవ హోమం కరిష్యే హరితేన మన్యస్వ హనుమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవితప్రసవాం ఓం అదో దేవా అవంతనో యతో విష్ణుర్విచక్రమే పృథివ్యాः సప్తధామభిः స్వాహ ఇదం విష్ణుర్విచక్రమే త్రేధానతి దేవదం సమూఢమస్య భాగం శిరే స్వాహ త్రీణి పదా విచక్రమే విష్ణుర్గోపా అదాభ్యः తతో ధర్మాన్ ధారయన్ స్వాహ విష్ణోః కర్మాణి పశ్యతేతో వ్రతాని పశ్పశే ఇంద్రస్య యుజ్యశఖా స్వాహ తద్విష్ణోః పరమం పదకం సదా పశ్యంతి సూర్యः దివీవ చక్షురారతగ్గు స్వాహ తద్విప్రాసో విపన్యవో జాగ్రవాగుం సస్సమిందతే విష్ణోర్యత్పరమం పదగ్గు స్వాహ ఓం భూ స్వాహ ఓం భువ స్వాహ ఓం శివ స్వాహ ఓం భోర్భువస్సువ స్వాహ హరితేన్వమగ్రస్తాహం హనుమతేన్వమగ్రస్తాహం సరస్వతేన్వమగ్రస్తాహం దేవసవితప్రాసావీः శ్రీ శ్రీనివాసస్వామినः వైవాహిక మహోత్సవ కర్మణి అంతహం కరిష్యే హరితేన మన్యస్వ హనుమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవితప్రసవాం ఓం యదస్య కర్మణోత్యరీరిచం యద్వాన్యోనమిహాకరం అగ్నిష్టస్విష్టకృద్విద్వాన్ సర్వగ్రస్విష్టకం సుహృతం కరోతు స్వాహ అగ్నయే స్విష్టకృతే సుహృత హుతాహుతీనాం కామానాగం సమర్థయిత్రే స్వాహ అగ్నయే స్వాహ అగ్నయేన్నాథాయ స్వాహ అగ్నయేన్నపతయే స్వాహ ప్రజాపతయే స్వాహ ఇంద్రాయ స్వాహ విశ్వేభ్యో దేవేభ్య స్వాహ సర్వాభ్యో దేవతాభ్య స్వాహ సర్వత్రైవాదిష్టకం సర్వత్రైవానాదిష్టం దేవతమముష్మై స్వాహ యన్మ. वास्तुपते नमो वास्तुपतये स्वाहा। यन्म आत्मनो मिन्दाभूतग्निस्तत्पुनराह जातवेदा विचर्षणि स्वाहा। पुनरग्निश्चक्षुरदात् पुनरिन्द्रो बृहस्पतिः पुनर्मे अश्विना युवं चक्षुरादत्तमक्षो स्वाहा। इष्टेभ्यः स्वाहा। वचनिष्टेभ्यः स्वाहा। भेषजं दुरिष्ट्यै स्वाहा। दौराद्यै स्वाहा। दैवीभ्यः स्वाहा। तनुभ्यः स्वाहा। ऋद्ध्यै स्वाहा। समृद्ध्यै स्वाहा। सर्वसमृद्ध्यै स्वाहा। येतो अस्येदिषीमहि स्वाहा। समितसि तेजोसि तेजोमयि देहि स्वाहा। यमस्य धीमहि स्वाहा। सूर्यस्य धीमहि चक्षुर्मे पाहि स्वाहा। सोमस्य धीमहि चित्तं मे पाहि स्वाहा। वायोर्धीमहि प्राणान् मे पाहि स्वाहा। ब्रह्मणो धीमहि बुद्धिं मे पाहि स्वाहा। सप्तते अग्ने समितः सप्त जिह्वा सप्त ऋषयः सप्त धाम प्रियाणि सप्त होत्रा सप्त धात्वा यजन्ति सप्तयो नेराप्रणश्वाघृतेन स्वाहा। व्रतधान विद्वाननिष्टभृतेन पूर्णमाहुतिं जुहामि मनसा प्रजापतये स्वाहा। अग्निर्भुक्तग् स्वाहा। वेदिर्भुक्तग् स्वाहा। द्योर्भुक्तग् स्वाहा। पृथिवीभुक्तग् स्वाहा। वोषधि वनस्पति गन्धर्वाप्सरसश्चैव भुक्तग् स्वाहा। अग्निर्जीर्णग् स्वाहा। वेदिर्जीर्णग् स्वाहा। द्योर्जीर्णग् स्वाहा। पृथिवीजीर्णग् स्वाहा। वोषधि वनस्पति गन्धर्वाप्सरसश्चैव जीर्णग् स्वाहा। सप्तते अग्ने समितः सप्त जिह्वा सप्त ऋषयः सप्त धाम प्रियाणि सप्त होत्रा सप्त धात्वा यजन्ति सप्तयो नेराप्रणश्वा घृतेन स्वाहा। व्रतधान विद्वाननुष्टुभृतेन पूर्णमाहुतिं जुहोमि मनसा प्रजापतये स्वाहा। आद्यशेषम् इन्द्राय जुहोमि स्वाहा। अग्निस्तृप्यतो वेदिस्तृप्यतो ज्योस्तृप्यतो पृथिवीस्तृप्यतो ब्रह्माद्यास्तृप्यन्ताम्। सरस्वतेन मग्स्ताः देवसवितप्रासाभिः। आवाहितदेवताभ्यो नमः। यदाशकं यदास्थानं प्रेषयामि। शोभनार्थं क्षेमाय पुनरागमनाय च। पवित्रमसि पवित्रं मे भूयात् सर्वसन्मे भूयात् स्वा सर्वं मे भूयात् स्वाहा। अक्षतमक्षित्य जुहोमि अक्षतमिमा मे क्षेष्ठा। पश्चिमतः परिधिमुपनया उत्तरतः परिधिमुपनया दक्षिणतः परिधिमुपनया। पश्चिमतो विष्णोः सदनमसि उत्तरतो विष्णोः सदनमसि प्राच्यां विष्णोः सदनमसि। विशुद्ध्या आप्यायन्तामापवोषधयो मरतां पृषतेस्तदिवं गच्छ ततो नो वृष्टिमेरय स्वाहा। क्षुद्यन्तां देवसदनं क्षुद्यन्तां। शुद्यन्तां देवसदनगुं शुद्यन्तां देवसदनं। भूतिस्मादे लभते नित्यगुं सर्वयज्ञकृतं भवेत्। अग्निमारतयो आदित्यः सोमो नमः। त्रयायुषं जमदग्ने कश्यपस्य त्रयायुषं यद्देवानां त्रयायुषं तन्मे अस्तु त्रयायुषं। दीर्घायुत्वाय बलाय शताय शतं च वर्चसे त्रयायुषम्। आपोहिष्टामयो भुवस्तान भूरजेत धातना महेरणाय चक्षुषे योवश्यवतमोरसस्तस्य भाजयते हनः उषतिरिव मातरः तस्मा अरङ्गमाम वो यस्शिक्षया इजन्वधा आपो जनेता जनः। ओं च मे स्वरश्च मे यज्ञोपचते नमश्च। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा सुकृते स्वभावान् करोमि यद्यत् सकलं परस्मै श्रीमन्नारायणायेति समर्पयामि। श्री श्रीनिवासार्पणमस्तु। तत्सद्ब्रह्मार्पणमस्तु। अग्ने नमः। गुडोपहार निवेदयामि। आद्योपहार निवेदयामि। सर्वोपचारान् समर्पयामि। ಕಲ್ಯಾಣೋತ್ಸವಕ್ಕೆ ಸಂಬಂಧಪಟ್ಟಂತೆ ಇದೀಗ ಎಲ್ಲ ಪ್ರಕ್ರಿಯೆಗಳು ಪೂರ್ಣಗೊಂಡಿವೆ. ಆ ಭಗವಂತನ ದಿವ್ಯವಾದಂತಹ ನಾಮಸ್ಮರಣೆಯೊಂದಿಗೆ ಸರ್ವದೋಷ ಪ್ರಾಯಶ್ಚಿತ್ತವಾಗಿ ಭಗವಂತನ ನಾಮಸ್ಮರಣೆಯನ್ನು ಮಾಡುತ್ತಾರೆ. ಆದ್ದರಿಂದ ಆ ಭಗವಂತನ ನಾಮೋಚ್ಚಾರಣೆಯೇ ಸರ್ವವಿಧವಾದ ದೋಷಗಳನ್ನು ಹೋಗಲಾಡಿಸುತ್ತದೆ. ಅಂತಹ ಮಹತ್ವಪೂರ್ಣವಾದ ಪ್ರಕ್ರಿಯೆಯನ್ನು ಪೂರ್ಣಗೊಳಿಸಿ ಇದೀಗ ವಾರಣಮಾಯಿರಂ ಎನ್ನುವ ಪ್ರಕ್ರಿಯೆಯನ್ನು ನಿರ್ವಹಿಸುತ್ತಿರುವುದನ್ನು ತಾವು ಗಮನಿಸುತ್ತಿದ್ದೀರಿ. ವಾರಣಮಾಯಿರಂ ಎನ್ನುವುದು ಗೋದಾದೇವಿಯ ದಿವ್ಯವಾದಂತಹ ಚರಿತ್ರೆಯ ಪ್ರತಿರೂಪವಾಗಿದೆ. ಗೋದಾದೇವಿ ತಾನು ಸ್ವಯಂ ಆ ಭಗವಂತನನ್ನು ಕಾಣುವುದಕ್ಕಾಗಿ ಮಾಡಿದಂತಹ ಪ್ರಯತ್ನ, ಆ ಭಗವಂತನ ದಿವ್ಯವಾದಂತಹ ಒಂದು ಸಾನ್ನಿಧ್ಯವನ್ನು ಸೇರಿದಂತಹ ಗೋದಾದೇವಿಯ ದಿವ್ಯವಾದಂತಹ ಚರಿತ್ರೆ ವಾರಣಮಾಯಿರಂ ಎನ್ನುವಂತಹ ಒಂದು ಪ್ರಕ್ರಿಯೆಯ ಹಿನ್ನೆಲೆಯಲ್ಲಿ ಅಡಕವಾಗಿದೆ. ಈ ಮಹತ್ವಪೂರ್ಣವಾದಂತಹ ಒಂದು ಪ್ರಕ್ರಿಯೆಯನ್ನು ವೀಕ್ಷಿಸಿದ್ದೀರಿ. ಈ ಪರಮಾತ್ಮನ ದಿವ್ಯವಾದಂತಹ ಪ್ರಕ್ರಿಯೆಯನ್ನು ವೀಕ್ಷಿಸುತ್ತಾ ಇದೀಗ ಮಾಲಾ ಪರಿವರ್ತನೆ ಎನ್ನುವ ಕಾರ್ಯಕ್ರಮ, ಭಗವಂತನ ಕೊರಳಲ್ಲಿ ವಿರಾಜಮಾನವಾಗಿರುವ ಪುಷ್ಪಮಾಲಿಕೆಯನ್ನು ಶ್ರೀದೇವಿ ಭೂದೇವಿಯರು ಧಾರಣೆ ಮಾಡುತ್ತಾರೆ. ಅದೇ ರೀತಿಯಲ್ಲಿ ಆ ವಧುಗಳಿಂದ ಬಂದಂತಹ ಮಾಲಿಕೆಯನ್ನು ಪರಮಾತ್ಮನೂ ಕೂಡ ಧರಿಸುತ್ತಾನೆ. ಹೀಗೆ 3 ಬಾರಿ ನಡೆಯುವಂತಹ ಒಂದು ಪ್ರಕ್ರಿಯೆ ಇದಾಗಿದೆ. ಶ್ರೀದೇವಿ ಭೂದೇವಿಯರ ಕಂಠವನ್ನು ಅಲಂಕರಿಸಿದಂತಹ ಮಾಲಿಕೆಯನ್ನು ಪರಮಾತ್ಮನು ತಾನು ಸ್ವೀಕರಿಸಿ ಶ್ರೀದೇವಿ ಭೂದೇವಿಯರನ್ನು ಕೂಡ ತನ್ನವರನ್ನಾಗಿಸಿಕೊಳ್ಳುತ್ತಾನೆ. ಆ ರೀತಿಯಾದಂತಹ ಒಂದು ಸ್ವೀಕಾರದ ಸಂಕೇತವಾಗಿ ಈ ಮಾಲಾ ಪರಿವರ್ತನೆ ನಡೆಯುವುದನ್ನು ತಾವು ವೀಕ್ಷಿಸುತ್ತೀರಿ. ಶ್ರೀ ಶ್ರೀನಿವಾಸನ ಪರಿಪೂರ್ಣ ಅನುಗ್ರಹ ಭಕ್ತಜನರಿಗೆ ಪ್ರಾಪ್ತವಾಗಲಿ ಎಂದು ಈ ಸಂದರ್ಭದಲ್ಲಿ ಪ್ರಾರ್ಥನೆಯನ್ನು ಮಾಡಿ ಶ್ರೀನಿವಾಸನ ಪರಿಪೂರ್ಣ ಅನುಗ್ರಹವನ್ನು ನಾವೆಲ್ಲರೂ ಪಡೆದು ಧನ್ಯರಾಗೋಣ. ಶ್ರೀ ವೆಂಕಟಾಚಲಾಧೀಶ್ವರನ ಪರಿಪೂರ್ಣವಾದಂತಹ ಅನುಗ್ರಹದಿಂದ ನಾವೆಲ್ಲರೂ ಧನ್ಯರಾಗಿ ಶ್ರೀ ಶ್ರೀನಿವಾಸನ ದಿವ್ಯವಾದಂತಹ ಒಂದು ಕೃಪೆಗೆ ಪಾತ್ರರಾಗೋಣ. ಮುಂದೆ ಅಕ್ಷತಾರೋಪಣೆ ಮೊದಲಾದ ಕಾರ್ಯಕ್ರಮಗಳನ್ನು ನಿರ್ವಹಿಸುತ್ತಾರೆ. ಈ ಎಲ್ಲವನ್ನೂ ಕೂಡ ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ಭಕ್ತಿ ಚಾನಲ್ ಭಕ್ತರಿಗಾಗಿ ಬಿತ್ತರಿಸಿದೆ. ಮುಂದೆ ನಡೆಯುವಂತಹ ಕಾರ್ಯಕ್ರಮಗಳನ್ನು ವೀಕ್ಷಿಸಿ ನಾವೆಲ್ಲರೂ ಕೃತಾರ್ಥರಾಗೋಣ. ನಮೋ ವೆಂಕಟೇಶಾಯ. పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి.